वाक्यवाक्चिलं राजते वाङ्मयं नवरसरुचिरम् सा जयति जगति वाणी कवेराराध्या काव्यात्मरूपा जानुभ्यां चलन्डिम्बोऽयं सर्वप्रथमम् अहं क्षमां याचे। अत्र काव्यद्वयम् अस्ति, एकं छन्दसा द्वितीयम् अपरं च तद्विरहितमस्ति। पूर्वं छन्दसा चलामि। तदीयदेशवर्णनं हरि कथं विधास्यति। द्विजा प्रवृत्त कामना विमन्द भक्ति भावना, द्विजा प्रवृत्त भावना विमन्द भक्ति भावना, गतात्ममान रासय विडम्बरैक साधना, गतात्ममान रासय विडम्बरैक साधना। उपायनैक लालसा हि यत्र देव पूजका, उपायनैक लालसा हि यत्र देव पूजका, तदीय देश वर्णनं हरि कथं विधास्यति, तदीय देश वर्णनं हरि कथं विधास्यति। न कोऽपि कर्तुमीहते गृहेषु वेद घोषणा, न कोऽपि कर्तुमीहते गृहेषु वेद घोषणा, विमन्त्रिता विसर्जिता वनेषु वेद वेदिका, वनेषु वेद वेदिका, कनिष्ठिका प्रतिष्ठिता हि यत्र सोमयाजका, कनिष्ठिका प्रतिष्ठिता हि यत्र सोमयाजका, तदीय देश रक्षणं तदीय देश गौरवं हरि कथं विधास्यति, तदीय देश वर्णनं हरि कथं विधास्यति। असंख्यवाद वादने विभिन्नवाद वादिना स्वसंप्रदाय साधने रता सदैव भाषणे, स्वसंप्रदाय साधने रता सदैव भाषणे। न धर्ममत्र भासते क्वचिद् यत्र धार्मिक, न धर्ममत्र भासते क्वचिद् यत्र धार्मिक, तदीय देश रक्षणं तदीय देश गौरवं तदीय देश वर्णनं हरि कथं विधास्यति। विभूति मंडिता मठेषु हस्त्रपात्रका, विभूति मंडिता मठेषु हस्त्रपात्रका, महीपतिव पूजिता विशेष सौख्य संगता, महीपतिव पूजिता विशेष सौख्य संगता। विमुक्त मोक्ष भावना यदीय देश भिक्षुका, विमुक्त मोक्ष भावना यदीय देश भिक्षुका, तदीय देश वर्णनं तदीय देश रक्षणं तदीय देश गौरवं हरि कथं विधास्यति। विगर्हिता विमर्दिता सुसंस्कृतेन संस्कृति, विगर्हिता विमर्दिता सुसंस्कृतेन संस्कृति, प्रशंसिता सुपोषिता विहेय पश्चिमाधृति, प्रशंसिता सुपोषिता विहेय पश्चिमाधृति। प्रणग्नतावतारिता यदीय चित्रपट्टके, प्रणग्नतावतारिता यदीय चित्रपट्टके, तदीय देश रक्षणं तदीय देश गौरवं तदीय देश वर्णनं हरि कथं विधास्यति, तदीय देश वर्णनं हरि कथं विधास्यति। एवं अन्यत् वस्तुतः समाचारपत्रेषु प्रतिदिनं पाठं मनो रचितं भवति। कन्याभ्रूणहत्या महती इयं समस्या वर्तते भारतस्य, अस्माकं समाजस्य। यत्र वक्तुं तु वयं वदामः यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः, वस्तुतः न आचरामः। अयि मानवत्वं मानवतां विजहासि कथम्, अयि मानवत्वं मानवतां विजहासि कथं, गर्भगतां कन्येति मतां हन्तुं प्रयासि कथम्। अयि मानवत्वं
अयि मानव त्वं मानवतां विजहासि कथं गर्भगतां कन्येति मतां हन्तुं प्रयासि कथम् विषवल्लीरपि संवर्ध्य न हि कर्तयितुं युक्तं मृदुलतां सुमनो भरितां छेत्तुं युक्तं कथम् अयि मानव त्वं दानवताम् उपयासि कथम् अयि मानव त्वं मानवतां विजहासि कथम्। बेटी घर बाबुल के 2 दिन की मेहमान है, उसी को कुछ भाव को जो है समेटने की कोशिश की है इसमें। नाति चिरन्ते सदस्युषितुं मदभिलसितं रात्रौ वासो जाते प्रभाते चटके वोड्डयितं स्निग्धम् असनं मधुमाद्वीकं नास्ति मदीप्सितं फलवल्कलतुष्टाहं तातत्त्वं बिभेसि कथम्। गर्भगता कन्या है, वो अपने तात को ही साकुरी कथा कविता जो है उन्हीं को ही संबोधित करके कह रही है। अयि मानव त्वं दानवताम् उपयासि कथम् दिनद्वयं मे त्रस्थेयं ततः परनिकेतनम् कोकिलेव सखि सहभावं हित्वा यास्ये स्वयं कन्यान्यासो जनकमन्दिरे किन्न जानासि त्वं तद्रक्षणे हृदयहीनतां दर्शयसि कथम् अयि मानव त्वं दानवतामुपयासि कथम् कन्यात्वं खलु विज्ञानमते नृबीजरचितम् ततोऽसि जनिता जन्मनो मां वारयसि कथम् सबलस्त्वं अबलाहं प्राणान् मे हरसि कथम् अयि मानव त्वं मानवतां विजहासि कथम् अयि मानव त्वं दानवताम् उपयासि कथम् सुतासुतो वा भवितेति नियतेर्विनिश्चितं तज्जिघांसया विधिविरुद्धम् आचरसि कथम् जगति जन्म मुक्तिहेतुकम् इति श्रुतावुक्तम् मुक्तिपथानुसरणात् अज्ञां मां वारयसि कथम् अयि मानव त्वं दानवतामुपयासि कथम् पदे पदे बद्धं कष्टमयं हि कन्याजीवनं
पदे पदे बद्धं कष्टमयं हि कन्याजीवनम् जन्मनोपालम्बनम् आजीवनं कन्थासीवनम् अर्पणं समर्पणं जीवने नास्ति सुखक्षणम् अर्पणं समर्पणं जीवने नास्ति सुखक्षणम् वक्रमपि विधानं मार्जितुं मे यतसे कथम् अयि मानवत्वं मानवतां विजहासि कथम् अयि मानवत्वं दानवताम् उपयासि कथम् कन्यावारणैश्चिन्तय जगत् चलिष्यति कथम् नाहं भवितास्मि भवितारो मातरः तत्कथम् पुत्रं परिग्राहयितुं कन्यां मध्येष्यसि कथम् भ्रातेति मधुवचनैः स्वागतं स्यात् कथम् अयि मानवत्वं मानवतां विजहासि कथम् अयि मानवत्वं दानवताम् उपयासि कथम् तवाचरितैर्मातेति पदं स्थास्यति कथम् अयि मातस्त्वं पितरं नानुकूलयसि कथम् मौनव्रतैर्जनकनन्दिनीं दमयसि कथम् लोकगर्हितम् आत्महननम् आचरसि कथम् अयि मानवत्वं दानवता उपयासि कथम् मया ततमिदं सर्वमिति गीतोक्तं विश्रुतं जीवो ब्रह्मैव नापर इति वेदान्तिनां मतं पुत्रकामपापस्त्वं स्वर्लोकं समेष्यसि कथम् मनुर्भव प्रजातन्तुं छेत्तुं प्रवर्तसे कथम् अयि मानवत्वं मानवतां विजहासि कथम् अयि मानवत्वं दानवताम् उपयासि कथम् हत्या